श्री गणेशाय नमः। श्री परमात्मने नमः। ॐ शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं श्रीलक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। श्री विष्णु सहस्रनाम स्तोत्रम यस्या स्मरणमात्रेण जन्म संसार बंधनात् विमुच्यते। नमस्तस्मै विष्णवे प्रभविष्णवे। नमः समस्तभूतानां मादिभूताय भूभृते अनेक रूपाय विष्णवे प्रभविष्णवे। वैशम्पायनुवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत। युधिष्ठिरुवाच किमेकं दैवतं लोके किं वाप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुर्युर्मानवाः शुभं। को धर्मः सर्वधर्माणां धर्मोऽधिकतमो मतः। को धर्मः सर्वधर्माणां भवतः परमो मतः। किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभुं देवदेव मनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततं स्थितः। तमेवोचार्चयन् नित्यं भक्त्या पुरुषमव्ययं ध्यायन् स्मरन्नमस्यस्य यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं ईश्वरनित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवं। एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः। यद्भक्त्या पुण्डरीकाक्षं स्तवेर्चे नरासदः। परमं यो महतेजः परमं यो महातपः परमं यो महद्ब्रह्मा परमं यः परायणं पवित्राणां पवित्रं यो मंगलानां च मंगलं दैवतं देवतानां च भूतानां यो व्यापिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् स प्रलयं यान्ति पुनरेवायुवक्षये। तस्य लोकाप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहं। यानि नामानि गौणानि विख्यातानि महात्मना ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ओम विश्वं विष्णुर्वसटकारो भूतभव्या भवत्प्रभु भूतकीर्तिभूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानः पुरुषेश्वरः नारसिंहबभुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वाशिवास्ताणुर्भूतादिनिर्धिरव्यया सम्भवो भावनो भरता प्रभुः प्रभुरीश्वरः। स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वना अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेशः पद्मनाभो मराप्रभु विश्वकर्मा मनुस्त्वष्टा स्तविष्टः स्तविरो ध्रुवः। अग्रायः शास्ता कृष्णो लोहिताक्षः प्रतर्जनः प्रभूतः श्रीककुब्धाम पवित्रं मंगलं परम। ईशानः प्राणदा प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमाक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मानः। सुरेशः शरणं शर्मः विश्वरेताः प्रजाभवः अह संवत्सरो व्यालः प्रत्यया सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिराजुतः विरसा कपिरमे आत्मा सर्वयोगविनिश्रितः वसुर्वसुमनाः सत्यः समात्मा समिता समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो पौशिरा बभ्रुः विश्वयोनिः शुचि सर्वाः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानु विश्वक्सेनो
जनार्दनः वेदो वेदविद्व्यङ्गो वेदाङ्गो वेदविद्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहा चतुर्दृष्टा चतुर्भुजः ब्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनगो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरुर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वैद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्या बभू श्रीमान् मे आत्मा महाद्रिक महेश्वासो मही भरता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीश्रुतमनोहंसः सुपर्णो भुजगौतमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंहः संधाता सन्निमान् स्थिरः अजोदुमर्षणः शास्ता विस्मृतात्मा सुरारिः गुरुर्गुरुतमो धामः सत्यः सत्यपराक्रमः निमिषो निमिषः सरगवी वाचस्पतिरुदारदीः अग्रणी ग्रामणीः श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृतात्मा संवृतः संप्रवर्धनः अह संवर्तको वहिनी रनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वाधिगुविश्वभुग्विभु सत्कर्ता सत्कृता साधुर्जहनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टः श्रेष्ठकीर्तिः सिद्धार्था सिद्धसङ्कल्प सिद्धिदः सिद्धिसाधनः वृषायि वृषभो विष्णु वृषपरवा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपा चिविष्टः प्रकाशनः ओजस्तेजोदुतीधरः प्रकाशात्मा प्रतापनः रिद्धः स्पष्टाक्षरो मन्त्रा चन्द्रांशु भास्कराद्युतिः अमृतांशोद्भवो भानुः शशबिन्दुः सुरेश्वरः ओखजं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्या भवनाथः पवनः पावनो नलः कामः कामकृतकान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगावर्तो नैकमायो महासना अदृशो व्यक्तरूपश्च सहस्रजिदनन्तजित इष्टो विशिष्टः शिष्टेष्टा शिखण्डी नौसो वृषः क्रोधः क्रोधकृतकर्ता विश्वबाहुर्महीधरः अच्युतः प्रतिता प्राणः प्राणदो वासभानुजाः अपां निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्धा स्कन्धरो धुर्यो वरदो वायुवाहन वासुदेवो बृहद्भानु राजदेवः पुरन्दरः अशोकस्तारः शूरः शौरी जनेश्वरा अनुकूलः सताव्रतः पद्मी पद्मनिवेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृतः महर्दीर्घो वृद्धात्मा महाक्षो गरुडाध्वजः अतुलः सर्वो भीमः समयज्ञो हविर्हरि सर्वलक्षणलक्षण्यो लक्ष्मीवान् स्मृतिञ्जया भिक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मितासनः उद्भवा क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्धिः परम स्पष्ट तुष्टा पुष्टः सुवेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नया वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवा पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतु सुदर्शनाकालः परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणा विस्तारः स्थावरस्ताणुः प्रमाणं बीजमव्ययं वा अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विष्णास्तविष्टो भूधर्मयूपो महामकः नक्षत्रनिर्नक्षत्री क्षमा क्षामः समीहना यज्ञैजो महीजस्य कर्तु सततं सतां गति सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमं वा सुवर्तः सुमुखः सूक्ष्मः
सुघोषः सुगदा सुहृता मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्वावसो व्यापी नैकात्मा नैकर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप्त धर्मकृतधर्मी सदा शतक्षरमक्षरं मा अभिज्ञाता सहस्रासुरविधाता कृतलक्षणा गवस्तिनेमि सत्वस्था शिवो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृतगुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातना शरीरभूतभृतभोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो वृतवः सोमा पुरजितपुरुषोत्तमः विनयो जयः सत्यसन्धो दासारः सात्तांपति जीवो विनेता साक्षी मुकुन्दो मितविक्रमः अम्बोनिधिरनन्तात्मा महोदजी सयोन्तकः अजो महारः स्वाभाव्यो जिता मित्रः प्रमोदना आनंदो नंदनो नंदः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपतिः तिरुपदा तिरसाध्यक्षो महाशृंगः कृतांकृता महाबराहो गोविंदः सुसेनः कनकांगदी गुह्यो गभीरो गहनो गुप्तचक्र गदाधरः वेदाः स्वांगोजितः कृष्णो दृढ़ः शंकर सुणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगानंदी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः साष्णुगतिसत्तमः सुधन्वा खंडपरशु दारुणो दर्विणा प्रदः दिव्यस्फुरिक सर्वदिग्व्यासो वाचस्पतिरयो निजः तिरसामः सामगः सामा निर्वाणं भेखजं विशाख संन्यासकृतमा शान्तो निष्ठा शान्तिः परायणं वा शुभांगः शान्तिदा सृष्टा कुमुदा कुवलेशयः गोहितो गोपतिर्गोपता वृषभाक्षो वृषाप्रिया अनिवर्ति निवृतात्मा संक्षेपता क्षेम कृषिवः श्रीवत्सवक्षाः श्रीवासः श्रीपतिः श्रीमतांबरः श्रीधः श्रीसा श्रीनिवासः श्रीनिधि श्रीविभावना श्रीधरा श्रीकरा श्रेयः श्रीमालोकत्रयाश्रयः स्वच्छा स्वंगः सतानंदो नंदिर्ज्योतिर्गणेश्वर विजितात्मा विधेयात्मा सत्कीर्ति छिन्न संशया उदीर्णः सरतक्षुरनीशः शाश्वत स्थिरा भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मान् अर्चितः कुंभो विशुद्धात्मा विशोधना अनिरुद्धो प्रतिरतः प्रद्युम्नो मितविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशया हरि कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्या बभू विष्णु वीरोनं तो धनंजया ब्रह्मण्यो ब्रह्मकृतवर्मा ब्रह्मा ब्रह्म विवर्धन ब्रह्मविद ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणा प्रिया महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तु महायज्वा महायज्ञो महाहवि स्तव्या स्तव्या स्तोत्रम स्तुति स्तोतारणा प्रियः पूर्णः पूरिता पुण्यः पुण्या कीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गतिः सत्कीर्तिः सत्ता सद्भूति सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासुन्योनलः दर्भः दर्पदो दीर्घतो दुर्धरोता पराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्ति रमूर्तिमान अनेक मूर्ति रव्यक्ता शतमूर्ति शताननः एको नैकः सवः काकिं यत्तत्पदमनुत्तमं वा लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांग चंद्रांगदी वीरः विषमा शून्यो गिरता शीरचलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक सुमेधा मेधजो धन्यः सत्यमेधा धराधरः तेजो विरसो द्वितीधरः सर्वशस्त्रभृतांबरः प्रग्रहो निग्रहो व्यग्रो नैकशृंगो गदाग्रजः चतुर्मूर्तिर्चतुर्बाहुर चतुर्व्यूह चतुर्गतिः चतुरात्मा चतुर्भावा चतुर्वेद विवेकपात समावर्तो निवृत्तात्मा दुर्दयो दुरतिक्रमः
दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभांगो लोकसारंगः सुतं तु स्तंतुर्वर्धनः इंद्रकर्मा महाकर्मा कीर्तकर्मा कृतागमः उद्भवा सुंदरा सुंदो रत्ननाभः सुलोचनः अर्को वाजसनः श्रृंगी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागीश्वरेश्वरा महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुंदरः कुंदः पर्जन्यः पावनो नीलः अमृतासो मृता बपू सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजितुर्तापनः न्यग्रो दोदुम्बरो अश्वचाणूरान्द्रनिसूदनः सहस्रार्चिः सप्तजिह्वा सप्तैदः सप्तवाहनः अमूर्तिरनगोचिन्त्यो भयकृतभयनाशनः अणुबृहत्कशास्तूलो गुणभिर्निर्गुणो महान् अधृता स्वधृता स्वास्या प्राङ्वंशो वंशवर्धनः भारवृत कथितो योगी योगी सह सर्वकामदः आश्रमः सर्वणाक्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दंडो दमिताधमः अपराजितः सर्वसहो नियमता नियमो यमः सत्ववान् सात्विका सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियारोहरः प्रियाकृतप्रीतिवर्धनः विहाया शक्तिर्ज्योतिर्सुरुचिर्हुत विभु रविविरोचना सूर्यः सविता रविलोचनः अनंतो हुत भुग्भोक्ता सुखदो नैकजो गर्जः अनिर्विष्णा सदा महर्षि लोकाधिष्ठान मद्भुतः सनातनतमः कपिलः कपिलप्रिया स्वस्तिदा स्वस्ति कृतस्वस्ति स्वस्ति भुग स्वस्ति दक्षिणा अरोदरा कुंडली चक्री विक्रमूर्जित शासनः शब्दातिगाः शब्दसः शिशिरः सर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः छमिणाम्बरः वीरतमो वीतभयः पुण्य सर्वण कीर्तनः उतारणो दुष्कृतः पुण्यो दुष्पनाशनः वीरः रक्षणा समतो जीवनः पर्यवसितः अनंत रूपो अनंत श्रीजित मन्युर्भयार्पः चतुरस्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्वोः लक्ष्मीः सुवीरो रुचिरांगदः जन्नो जनमादिर्भीमो भीमपराक्रमः आधार निलयो धाता पुष्पहासः प्रजागरः ऊर्ध्वगा सत्पथाचारः प्राणदः प्रणवापणः प्रमाणं प्राणनिलयः प्राणभृतप्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिकः भूर्व स्वस्तिरुस्तार सविता प्रपितामह यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहन यज्ञभिर्द यज्ञकृत यज्ञ यज्ञभुग यज्ञ साधना यज्ञांत कृत यज्ञ गुह्या मनमनादेव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकी नंदनः श्रेष्ठः क्षितिशः पापनाशनः संगबृंदकी चक्री सारंग धन्वा गदाधरः रथांगपाणिरक्षोभ्यः सर्वपरहरणायुधः नमोस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरूरुवाहवे सहस्रनामने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितं वा या इदं शृणुया नित्यं यस्यापि परिकीर्तयेत नाशुवं प्राप्नुयात् किञ्चित् सौमुत्रेह मानवः वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानुवाप्नुयात् कामी प्रजार्थी प्राप्नुयात् प्रजाम् भक्तिमाना यः सदोत्थाय शुचिस्तद्गतमानसा सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत यशः प्राप्नोति विपुलं ज्ञातिप्रधानमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजस विन्दति भवत्यरोगो द्युतिमान् बलरूपा गुणान्विता रोगार्थो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तु मुच्येतापन आपदः दुर्गाणितरत्यासु पुरुषः पुरुषोत्तमं ईश्वरनाम सहस्रेण नित्यं भक्ति समन्विता वासुदेवा सरयो मर्त्यो वासुदेवा परायणः सर्वपाप विशुद्धात्मा याति ब्रह्मा सनातनं न वासुदेव भक्तानाम् अशुभं विदते क्वचित् जन्म मृत्यु जरा व्याधि भयं नैवोपजायते इमं स्थिवं मदीयानः सरदा भक्ति समन्विता युजेतात्मसुखात् शान्ति
सिद्धिर्ति स्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुवा मति भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे द्योः सचन्द्रार्कनक्षत्रा खं दिशोर्भूर्मोदधि वासुदेवस्य वीरेण विधृतानि महात्मना ससुरासुरगन्धर्वं सयक्षोरगलाक्षसं वा जगद्वशे वर्तेदं कृष्णस्य सचराचरं वा इंद्रियाणि मनोबुद्धिः सत्वं तेजो बलं धृति वासुदेवात्मकन्याहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानः माचारः प्रथमं परिकल्पते आचारा प्रभो धर्मो धर्मस्य प्रभुराच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जगमा जगमं चेदं जगनारायणोद्भवं योगो ज्ञानं तथा सांख्यं विद्याः शिल्पादिकर्म च वेदाः शास्त्राणि विज्ञानमेतत्सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतानेकशः त्रैलोकान् व्याप्य भूतात्मा भुगते विश्वभुगव्या इमस्तमं भगवतो विष्णुर्व्यासेन कीर्तितं वा पठेर्या इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुवाप्यं वा भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम् ओम तत्सदिति श्रीमहाभारते सप्तसहस्रयां संहितायां वैयासिक्यां मानुशासनिके पर्वणि भीष्मयुधिष्ठिरसंवादे श्रीविष्णुर्दिव्यसहस्रनाम पाठे स्तोत्रं भगवान् नारायणम् अर्पणमस्तु। मे कामः सन्तु मे कामः सत्या सन्तु मे कामः। ॐ सशङ्खचक्रं सकरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभाश्रियं नमामि विष्णुं शिरसा चतुर्भुजं।